नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने तथैकरूपरूपाय विष्णवे प्रभविष्णवे वो नमो विष्णवे प्रभविष्णवे वैशम्पाय नमः चत्वा धर्मानशेषेण पावनांश सर्वशः युधिष्ठिरः शान्तनवं पुनरे भाग्यवासते विष्णुरोवाच विवेकं दैवतं भोगे किं भावेकं परागिणं सुमन्तकं कमर्चन्तः प्रात्वयुर्धारमाशुभम् ओधर्मः सर्वगन्धाणं भवतः परमो वदः किं जपं मुच्यते जन्म संसारबन्धनात् भीष्मोवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषस्तदोत्यतः तथैव चार्चयन् नित्यं भक्तापुरुषमव्ययं याजं स्तुवन्नवस्रं सृजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवन्नित्यं सर्वं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मघ्नं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवद्भुवं केशवे सर्वधर्माणां धर्मोऽधिगतमो मदः युक्तः पुण्डरीकाक्षं सवैरक्षेन्द्रस्ततः परमं जो महत्तेजा परमं जो महत्तपः परमं जो महत्ब्रह्म परमं व्यक्वरागणं पवित्राणां पवित्रं जो मङ्गलानं च मङ्गलं दैवतं देवतानां च भूतानं जो वयः पिता हृदः सर्वाणि भूतानि भवन्त्यादिकागभे यस्मिन् च प्रलयं शान्ति पदरे वयोक्षहे तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं हे शृणुपापभयापहं जानि नामानि गौढानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि गोदहे ऋषिर्नाम्नां सहस्रस्तवेदभ्यासो महामुनिः नन्दोऽनुष्ठितता देवो भगवान् देवकीसुतः मृतां शुद्धोपबीजं शक्तिर्देवकीनन्दनः सामावृयं तस्यः शान्तर्देव युज्यते विष्णुं ज्येष्ठं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्रान्तं नमामि पुरुषोत्तमं मत्सश्री विष्णो दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य वेदभ्यासो भगवान् ऋषिः अनुष्टुप्छन्दः महाविष्णुपरमात्मा श्रीमन्नारायणो देवता अमृतां शुद्धो वानृतिबीजं देवकीनन्दनः शक्तिः उद्भवः क्षोभणो देवा इति परमो मन्त्रः शङ्खवृन्नन्दके चक्रीतिकीनकं शाङ्गतन्भागतादरैत्यस्रं तथाङ्गमाणि दक्षोभ्यः जनेत्रं विसावासावगस्सावेति कवचम् आनन्दं परब्रह्मेति योनिहृतुः सुदर्शनकालः इति हि दिग्बन्धः विश्वरूपिति ध्यानम् हरिहरपुत्रय्यप्प स्वामी वेदा प्रीत्यर्थे प्रातःकाल संध्या पूजानि करे समस्त हरिहरपुत्रय्यप्प स्वामी भक्तानां प्रीत्यर्थंगः समस्त जमानस्य दावणगिरे ग्रामवासीनां भक्तानां प्रीत्यर्थंगः लोककल्याणार्थे सहस्रनामः पुष्पार्चन विनियोगः अतः ज्ञानं शीतोदन्मत्प्रदेशे शुचिमणिविलसत्सैकतेर्मुक्तिकानः आरागत्तासनस्तस्फटिकमणिनिवे मुक्तिर्के पण्डिताङ्गः शुभ्रैरभ्रैरभ्रै उपरि विरचिते मुक्तपीयूषवर्षै आनन्देन पुनीयाः गरिगरिनगरशङ् कपाणिर्मुकुन्दः भूपादो यस्य नाभिर्वेदसुरनिर्सन्दसूर्योचनेत्रे करुणावाचाशिरोद्भोर्मुखविदः नो यस्य वासोऽयमब्धिः अन्तस्त्वं यस्य विश्वं सुरनरकगो भोगि गन्धर्वदैत्यैः चित्तं ब्रह्मं यथेन्द्रं त्रिभुवनपुरुषं विष्णुदेशं नमामिः ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशैलं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिरध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं वेदश्यामं प्रीतकौशेयवासं श्रीभद्रान्तं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकाक्षं विष्णुं वन्दे सर्वलोकैकनाथं सजङ्गचक्रं सकरीटकुण्डलं सपीतवस्त्रं सरसीरक्षणं सहारवक्षस्थलशोभिकौस्तुभश्रीहं नमामि विष्णुं शिरसा चतुर्भुजं छायां पारिजातस्य हेम सिंहासनोपरिः आसीनमुपदश्यामः आयताक्षवलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं तुष्टमाश्रये विश्वं विष्णुर्वशत्कारो भूतभव्यभवत्प्रभुः भूततद्भूतवृद्धावो भूतात्मा भूतमावनः भूतात्मा परमात्मा च मुक्तानाहं परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षरेव च योगो योगविदाप्रधानपुरुषेश्वरः नारसिंहबुभुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्तानद्भूताद्विरव्ययः सम्भवो भामनो वर्तः प्रभुवः प्रभुरेश्वरः स्वयंभो शम्भुरादित्यः पुष्कराक्षुवः स्वनः अनादिनिधनोधातविदाधाधातुरत्तमः प्रमेयो ऋषिकेशः पद्मनाभो वरप्रभुः विश्वकर्मा वनस्तश्वस्तविष्टस्तविरोधवः अग्राय शासितः कृष्णो लोहिताक्षः प्रदत्तनः प्रभूतस्य कबुग्धामः पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे दन्धे मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेता प्रजापवः महत्संवत्सरो ध्यानावृत्तयः सर्वदर्शनः अजः सर्वेश्वरः सिद्धा सिद्धिः सर्वादिलक्ष्यः
कविरमेयात्मा सर्वयोगविनिःसृतः वसन्तसुमना सत्या समात्मा संवितस्तमः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाततिः रुद्रोपशिरावभ्यो विश्वयोनिः तुतिस्तवः अमृतः शाश्वतः स्थाणुः महातपाः सर्वतः सर्वविद्वान् विश्वक्सेनो जनार्दनः वेदो वेदविदभ्यङ्गो वेदान्तो वेदविद्गविः लोकाध्यक्षस्वराध्यक्षो धर्माध्यक्षकृतागतः चतुरात्मा चतुरव्यूहा चतुर्थं चतुर्भुजः राजिष्णर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनगो विजयो हेता विश्वजोनिपदत्वसुः उपेन्द्रो वामनः प्रांशो रमोकशतरोर्जितः अतीन्द्रियः सङ्ग्रहः सर्गो यथात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो वधुः अतीन्द्रियो महाभागो महत्साहो महाबलः महाबुद्धिः महावीर्यो महाशक्तिः महागतिः अनिर्देश वपुश्रीमानवे यात्मः महादिदृक् महेश्वासो मही भक्तश्रीनिवासरागतिः अनिरुद्धस्वरानन्दो गोविन्दो गोविदावतिः मरीचितमनोहंसस्वर्णो वृषभोत्तमः हिरण्यनाभसुरपाबद्धनाभः प्रजापतिः अमृत्युः सर्वदत्सिंहासन्धाता सन्निवांसिनः अजो दुर्मर्षणः शास्तः विश्वनात्मसुनारिः गुरुर्गुरुतमो दामा सत्यः सत्यपराक्रमः निमिषो निमिषसग्भेवादस्वदरदावतिः अग्रणे क्रामणे श्रीभागवतो नेता समीरणः सहस्रमूर्धा विश्वात्मः सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा सम्प्रतः सम्प्रवर्धनः अहस्संहर्तको बन्धिर्यो धरणीधरः सुप्रसादा प्रसन्नात्मा विश्वदृग्विश्वभद्विभुः सत्कर्ता सत्कृतः साधुर्जन्नुर्नारायणोदरः असङ्ख्येयो प्रमेयात्मविशिष्टशिष्टकृच्युतिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदसिद्धिसाधनः वृषागिर्षभो विष्णु विषपर्वांशोदरः वर्धनो वर्धमानस्तः विविक्तः सागरः सुभुजो दुर्धरो वाग्मी महीन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपासु विविष्टप्रकाशनः ओजस्ते ज्योतितरप्रकाशात्मप्रतापनरुद्धस्पष्टाक्षरमन्त्रः चन्द्रांशुभास्करकृतिः अमृतां शुद्धो मानुषसवेन्दुसरेश्वरः औषधं जगतस्येतो सत्यधर्मपराक्रमः भूतभव्यभवन्नाथा पवनः पावनोदरः कामः कामः वृत्तान्ता कामः कामवृतप्रभुः युधादिकृतिकावर्तो नैकबाजो महाशनः अदृश्यो व्यक्तरूपशः सहस्रचितनन्तचितः इष्टो विशिष्टशिष्टेश शिखण्डीनंशो वृषः क्रोधः क्रोधः कृत्कर्ता विश्वबाहुर्महीधरः अच्युतः वृत्रः प्राणो प्राणधो वासवानुजः अपां निधरविस्तारावप्रपत्तप्रतिशितः स्कन्दस्कन्दधरो तुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानो राधिदेव पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिः जनेश्वरः अनुकूलशितावर्तः बद्धैवध्वनिरक्षणः अद्मनाभो रविन्दाक्षाबद्धगर्भशैलव्रतमहर्तिरद्धवृद्धात्मः महक्षो गरुडध्वजः अतुलशरभो वीवासमयज्ञो हविधरिः सर्वलक्षणलक्षण्यो लक्ष्मीभासवितिञ्जयः इक्षरो रोगितो मार्गो हेतुर्दामोदरस्सहः महीधरो महाभागो वेगवान्विताशनः उद्भवः शोभनो देवा श्रीगर्भः परमेश्वरः करुणं कारुणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः सारदो ध्रुवः परद्भिः परमस्पष्टस्पुष्टस्पुष्टशवेशनः रामो विराम विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुष प्राणः प्रणवप्रतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरोक्षुजः यतुः सदर्शनकारा परमेष्टिपरिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणुः प्रमाणं बीजमभ्यहम् अर्थोदर्थो महाकोशो महाभोगो महातरः अनिर्भिण्डस्तविष्टो भूधर्मयोपवहामकः नक्षत्रदेवी नक्षत्रिः शिवः क्षावः समीहरः यज्ञगिज्जो वैद्यस्तः कृतं सत्रां सदागतिः सर्वदर्शी विमुक्तात्मा सर्वभक्तोद्धानवत्तमः सुव्रतः सुमुखः सूक्ष्मसुघोष सुगदस्सृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापरः सुवशो व्यापी नैकात्मनैककर्मकृतः वत्सरो वत्सरो वत्सीरत्नगर्भोदनेश्वरः धर्मकृद्धर्मकृद्धर्मे सदा सत्करमक्षरम् अभिज्ञाता सहस्रांशविदाता कृतलक्षणः तपस्तिनेमि सत्पस्ता सिंहो भूतमेश्वरः आदिदेवो महादेवो देवेशो देवद्गुरुः उत्तरो गोपतिर्गोप्ता गानकण्ठपुरातनः शरीरभूतरुद्भोक्ता कपिभ्यो भूरिदक्षिणः सोमपो मृतवः शोभापुरुचित्पुरुसत्तमः विनयो जयो सत्यसन्धो दाशार्हा सत्पदामतिः जीवो विनीता साक्षीः मुकुन्दो वितविक्रमः अम्बोधिनृणन्तात्मः महोदधिश्योन्तकः अजो महाद्य स्वाहा विजिता मित्रप्रमोदनः आनन्दोनन्दनोनन्दः सत्यधर्मादिविक्रमः महर्षिः क्षिराचार्यर्तज्ञो वेददीपतिः जीवदश्रितशाचक्षुमः सङ्घकृतान्तकृत्
वराहो गोविन्दः सुषेणः कनकान्तरिः कुक्षो कवीरगहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गजितः कृष्णो दृढः सङ्कर्षणोजितः वरुणो वारुणो वृक्षः पुष्कराक्षमहावनः भगवान् दगहानं देवनवादेहनायुधः आदित्यो ज्योतिरादित्या सहिष्णुपतिसप्तमः सुतन्भा कण्डपरशो नारुणो द्रविडप्रदः दिवः स्मृत्सर्वदिग्भासवाचस्पतिरजो निजः दिशामासामगस्सामनिर्भाणं पेषदं विशद सन्न्यासिकृत्यमा शान्तो निष्ठाः शान्तिः परागणं शुभाङ्गः शान्तिदातष्टाकुमधक्कुपदेशयः ओहितो गोपतिर्गोप्ता वृषभाक्षितप्रियः अनिवर्ते निवृत्तात्मा संक्षेप्तात्रेव कृत्सिमः श्रीवत्सवक्षश्रीवासा श्रीपतिः श्रीमतावरः श्रीधश्रीश श्रीनिवासा श्रीनिधिः श्रीविवामनः श्रीधरः श्रीकरश्रीहा श्रीभागोगतयाश्रयः स्वक्षस्वङ्गः चितानन्दो रन्धिर्ज्योति गणेश्वरः विजितात्मा विदेहात्मा सत्केश्चिन्न संशयः उदयन सर्वतश्चक्षुरणैषाशाश्वतस्थिरः भूषयो भूषणर्भूति विशोकशोकनाशनः अर्चिस्वानच्युतः कुम्भविशुद्धात्मविशोदनः अनिरुद्धो प्रतितः प्रद्युम्नो विदविक्रमः कालनेमि निहावीरः शौरिः शूरः जनेश्वरः त्रिलोकात्मा त्रिलोकेशं केशवकेशियारिः कामदेवः कामपारा कामीकान्तः कृतागमः अनिर्धेशवपुरविष्णुः वीरोरन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजामहोरगः महाक्रतुर्महाजग्महाजग्महाविः सप्तस्तवप्रियः स्तोत्रं सतिः स्तोतारणप्रियः पूर्णः पूरजिता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरवसुरेतावसत्ततः वसत्प्रदाः वसत्प्रसमनाहरिः सत्कृतिः सत्ता सद्भूत सत्परागिणः शूरसेनो यदश्रेष्ठा सन्निवासाश्यामनः भूतावासो वासुदेवः सर्वासुनिधोदरः दर्पः दर्पदो दृप्तो दुर्धरो तापराजनः विश्वमूर्ति महामूर्तिर्धिप्तमूर्तिरमूर्तिवादनेकमूर्तिरव्यक्तः शतामुरशताननः एकोनैकसवकक्किम्यक्तत्परमनुत्तमं लोकबन्धुल्लोकनाथो भादवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गुवरङ्गस्सन्दराङ्गदिः वीरः विषमः शून्यगताशिरजलस्तरः अमानीवानदो बान्धो लोकस्वामि त्रिलोकद्दिकसुमेधावेदशोधन्यः सप्तवेदाधराधरः तेजो वशोजतिधरः सर्वशस्त्रवृतामरः प्रग्रहो निग्रहो विद्गो नैकशृङ्गपदाग्रहः चतुर्मूर्तिश्चतुर्बाहो चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपद समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गतरावासुदारिः शुभाङ्गलोकसारङ्गसदन्तस्वन्तवर्धनः इन्द्रकर्माकर्माकृतकर्मागमः उद्गमः सुन्दरः सुन्दोरक्तनामसुलोचनः अर्कोवासनः शृङ्गे जयन्तः सर्वविद्यः सुवर्णबिन्दरक्षोभ्यः सर्वभागीश्वरेश्वरः महारथो महादत्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यपवनोदिनः अमृतांशोर्नभुः सर्वज्ञः सर्वतोमुखः सुरभः सुरतः सिद्धः शत्रुः चिच्चत्रुः तापनः निग्रोधोदुम्बरो शक्तः चन्द्रः सुन्दरः सहस्रासि सप्ततिभः सप्तैः सप्तवाहनः अमूर्तिर्नकोचिन्तो भयकृद्भयनाशनः अणो बृहत्कुशस्थूलर्गुणद्विर्गुणो महान् अद्भुतः सुधृतः स्वास्यः प्राग्वंशो वंशवर्धनः भानवृत्कटितो योगी योगीश सर्वकामदः आश्रमः श्रवणक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदतण्डोधमजितानवः अपराजिताः सर्वसहोर्यन्तानेमो यमः सत्त्वः सात्विकः सत्यः सत्यधर्मपरागणः अभिप्राया प्रियार्वोः प्रेकृत्प्रीतिवर्धन विभाजसकतिर्ज्योतिः सुरुचिरोदमग्न्योः रविर्वीरोचनः सूर्यः सवितारविलोचनः अनन्तवतमभोक्ता सुखदोनेकज्योतिरः अनिर्भिन्नसदामर्षीलोकाधिष्ठानवर्धनः सनातनतमः कपिरः कपिरव्ययः स्वस्तिरः स्वस्ति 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 भोक्षस्य अरोध्रकुण्डली चक्रे विक्रन्नोज्जलशासनः शब्दातिकः शब्दसः शिशिरः शर्वरीकरः अक्रूरप्रेशरो दक्षो दक्षिणः क्षिपिनामरः विद्वत्तमो वीतवयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःसप्तनाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तः इतमन्धुर्भयापः चतुरस्रो कबीरात्मः विदिशो व्यादिशो दशः अनादिर्भोर्भो लक्ष्मी सुवीरुचलाङ्गतः जननो जनजन्मादि भीमो भीमपरक्तमः आदादियोदातः पुष्पः सर्वजागरमूर्धकः सत्पदाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणवीय प्राणधत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मजन्म मृत्युचरातिकः भूर्भुवः स्वस्तुरुस्तारः सविता प्रवितामहः यज्ञो यज्ञवतिरज्ञा यज्ञाङ्गुयज्ञवाहनः यज्ञवृद्धज्ञकृद्धज्ञ यज्ञभो यज्ञसाधनः यज्ञान्तकृत्यज्ञाको
कुक्षवन्नवन्नादेव चात्मजो नियसयं जातो वैकानस्सामगायनः एवकेनन्दनः षष्ठक्षवेशपापनाशनशङ्करं नन्दकीचक्रेशाङ्गतन्भागतानरः रथाङ्गवाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणाय वोन्नमितिः वनवादेकदेशाङ्के शङ्के चक्रे च नन्दके श्रीमान्नारायणो विष्णुः वासुदेवो वृक्षो वनवादेकदेशाङ्के शङ्के चक्रे च नन्दके श्रीमान्नारायणो विष्णुः वासुदेवो वृक्षतुः वनवादेकदेशाङ्के शङ्के चक्रे च नन्दके श्रीमान्नारायणो विष्णुः वासुदेवो वृक्षतुः वासुदेवो वृक्षतुः वोन्नमितिः यतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं देगितं शृणुयानित्यं विस्ताविवरकीर्तये नाशुभं प्राप्नुयात् किञ्चित् स्वपुत्रे गजमानवः एधान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् ऐश्वरधनसमृद्धस्य शुद्धस्य लोकमाप्नुयात् धर्ममाप्नुयात् धर्मः वर्ताते चाप्तमाप्नुयात् कामानमाप्नुयात् कामप्रजाते चाप्नुयात् प्रजां भक्तिमान्यात् सदोत्कायात् सदेशज्जतमानसः सहस्रं वासुदेवस्य नाम्नां तत्प्रकीर्तये यश प्राप्नोति पुनं ख्याति प्राधान्यमेवचः अचलां सेवाप्नसेह प्राप्नदृत्तमहं नाभयं क्वचिदाप्नोति वीहं तेजस्तविन्दति भवत्तरो विद्यमान् वदरोपवणान्वितः रोगात्तमुचते रोगातद्धो उच्चेतवन्दः अजानुच्चेत वेतस्तु उच्चेतापन्नापदः दुर्गाणितिदर्त्यासो पुरुषः पुरुषोत्तमं स्तवन्नामशास्त्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयमाप्तो वासुदेवपरायणः सर्वपापविशुद्धात्मा जाति ब्रह्मसनातनं न वासुदेवभक्तानामशुभं विद्यते क्वचित् जन्ममृत्युजराव्याधिभयं नैवोपजातिमं स्तववधीयानः श्रद्धाभक्तिसमन्वितः युज्येतात्मा सुभक्षातिः श्रीधृतिस्मृतिकीर्तिभिः नक्रोदोर्जमासर्यं नरो भो नाशभामतिः भवन्ति गतपुण्यानाहं भक्तानाहं पुरुषोत्तमे दौसतं नर्कनक्षत्रः कन्दिशोर्भोर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः तसुरासुरगन्धर्वं सेक्षोरकराक्षं जगद्वशे वर्ततेदं कृष्णस्य रचनात्रमिन्द्रियाणि मनोबुद्धि सत्त्वं तेजोबलं दिः वासुदेवात्मकान्याहं क्षेत्रं क्षेत्रस्नेव च सर्वागमानवाचारं प्रथमं परिकल्पते आचारप्रभो धर्मो धर्मस्य प्रभुरच्युतः ऋषियपि करो देवः महाभूतानि नाथमः चन्द्रवाजैकवं चेदं जगन्नारायणोद्भवं लोको नन्ददासाख्यं विद्यादिकर्मजः एतथा शास्त्राणि विज्ञाहम् एतत्सर्वं जनार्दनादेवो विष्णो महद्भूतं पृथग्भूतान्येकजाति लोकाध्यापभूतात्मः भुङ्क्ते विश्वगव्ययः इमं समं भगवतो विष्णोर्व्यासेन कीर्तं पठेद्दिच्चेत् पुरुषः श्रीजप्रां रसकार्थ विश्वेश्वरपदं देवं जगतः प्रभुरव्ययं भजन्ते ये पुष्कराक्षमते यान्ति पराभवं तते यान्ति पराभवं बोधविद्याभिगुणोवाच पद्मभद्रविशालाक्षः पद्मनाभसरोत्तमभक्तानामनुरक्तानां त्राता भवजनार्दनः भगवानुवाच युवां नाम सहस्रेण सोक्तमिच्छति पाण्डवाः सोऽहमेकेन श्लोकेन सुत एव न संशयः सुत एव न संशयमोन्नमितिः व्यासोवाच वासनात् वासुदेवस्य वासम्भोरप्रियं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते वासुदेव नमोऽस्तुतमोन्नमितिः पार्वत्युवाच केनोपायनगुणाः विष्णोर्नाम सहस्रकं पठ्यते पण्डिते नित्यं श्रोत्रमिच्छाम्यहं प्रभोः अतः ईश्वरोवाच श्रीरामरामरामे मनोरभे सहस्रनाम तत्तुल्यं रामनामोरानभे श्रीरामरामरामेति रमे रामे मनोरभे सहस्रनाम तत्तुल्यं रामनामोरानभे श्रीरामरामरामेति रमे रामे मनोरभे सहस्रनाम तत्तुल्यं रामनामोरानभे रामनामोरानवोन्नमिति ब्रह्मोवाच नमस्त्वनन्ता सहस्रमूर्तेः सहस्रवाहशिशिरोरुबाहवे सहस्रनाम्ने पुरुषा शाश्वते सहस्रकोटिकधारणे नमः सहस्रकोटिकधारणे वोन्नमिति सञ्जयो वाच यत्र योगेश्वर कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिः ध्रुवानीतिर्मतिर्ममः भगवानुवाच अनन्यास्चिन्तयन्तो वागे जनापदयुपासते तेषां नित्याभियुक्तानः योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ताविषण्णस्थितिनास्तभीता घोरेषु दव्याधीषु वर्तमानाः सङ्कीर्तनारायण शब्दमात्रविमुक्तदुःखाः सुखिनो भवन्तो कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रवृत्ते स्वभावात् करोमि यद् सकलं परस्मै नारायणाय समर्पयामि ओम शान्तिः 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 हरिहरपुत्रय्यप्प स्वादिवता प्रीत्यर्थङ्गः प्रातःकालसन्ध्या पूजानिकर्षेणः समस्त दावणगिरे ग्रामवासीनां भक्तानां प्रीत्यर्थङ्गः समस्त हरिहरपुत्रय्यप्प स्वामी भक्तानां प्रीत्यर्थङ्गः सहस्रनामावलिः पुष्पार्चनपूजां सम्पूर्णं श्रीकृष्णार्पणमस्तु ओम शान्तिः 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 सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणं हरे विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरकं शाश्वतकं शिवमच्युतं नारायणं महात्मेजं विश्वात्मानं परागणं नारायणपरो ज्योतिरात्मा नारायणः परः
नारायणपरब्रह्म तत्त्वं नारायणपरः नारायणपरोऽध्यासाधानन्नारायणः परः यच्च किञ्चित् जगत्सर्वं दृश्यते सूयते विभ अन्तर्बहिश्च तत्सर्वं ह्यत्तनारायणस्थितः अनन्तमव्ययं तविगं समुद्भेदं विश्वशम्भुवम् पद्मकोशा प्रतीकाशं हृदयां चाप्यध्योपकाधोदिष्टाभ्यामुपरितिष्ठति ज्वानवानाकुलं भाति विश्वस्यायतनं महत् सन्ततकं शराविस्फलं भक्त्या कोशसन्निभं तस्यान्ते सुचरकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महालग्धे विश्वाप्तिर्विश्वतोमुखः भोग्रभग्निवदन्तस्तन्नाहारवचरकविः तीतकुर्तुमदश्राहि तस्मायस्तस्य सन्ततः सन्ताविजस्वं देहपातातलमस्तकः तस्य मध्ये वन्यशकाणियोद्धाविवस्थितः ईरतो गितमद्रस्वादुद्धुल्ये केववास्वः ईवारशोकवत्पन्नतीकभास्वतृणोपवा तस्यासिकाय मध्ये परमात्मायवस्थितः स ब्रह्म स शिव स हरिसन्धः स्वक्षर परमस्वराट् ॐ तद्ब्रह्म ॐ तद्राजो ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वं गोवित्पुरो नमः तत्सरदेवोदेशगुहायं विश्वमूर्तिषु त्वं यज्ञस्त्वं षट्कारस्तं विष्णुस्त्वं रुद्धस्त्वं इन्धस्त्वमग्निस्त्वमायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मपूर्वस्वरं प्रजापतिः रूपां पुष्पं भेद पुष्पवान् प्रजावाः पशुवान् भवति चन्द्रमाभा पुष्पं प्रजावाः पशुवान् भवति एवं वेद रूपं आयतनं वेद आयुष्मान् भवति निर्वा अपामायतनम् आयुष्मान् भवति योग्नेरायतनं वेद आयुष्मान् भवति योग्नेरायतनम् आयुष्मान् भवति एवं वेद रूपं आयतनं वेद आयुष्मान् भवति निर्वा अपामायतनम् आयुष्मान् भवति योरायतनं वेद आयुष्मान् भवति योरायतनम् आयुष्मान् भवति योगमायतनं वेद आयुष्मान् भवति सुभेदबन्धपावायतनं आयुष्मान् भवति योगश्रुतपद आयतनं वेद आयुष्मान् भवति योगश्रुतपद आयतनं आयुष्मान् भवति वेद योगमायतनं वेद आयुष्मान् भवति चन्द्राणिवापामायतनं आयुष्मान् भवति चन्द्राणावायतनं वेद आयुष्मान् भवति नक्षत्राणावायतनं आयुष्मान् भवति एवं वेद योगमायतनं वेद आयुष्मान् भवति संयोगापामायतनं आयुष्मान् भवति स्यायतनं वेद आयुष्मान् भवति वर्जन्यस्यायतनं आयुष्मान् भवति एवं वेद योगमायतनं वेद आयुष्मान् भवति वत्सलोभापामायतनं आयुष्मान् भवति स्यायतनं वेद आयुष्मान् भवति संवत्सरस्यायतनं आयुष्मान् भवति वेदायोक्सुनामं प्रतिष्ठितं वेदा प्रत्येव तिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेवे च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् गणाम्बिकायै विद्महे कर्मसिद्ध्यै च धीमहि तन्नो गौरी प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे स्वर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् दाशरथाय विद्महे रामकेवल्लभाय धीमहि तन्नः श्रीरामचन्द्रः प्रचोदयात् आञ्जनेयाय विद्महे महाबलाय धीमहि तन्नो हनुमान् प्रचोदयात् वज्रनकाय विद्महे ज्येष्ठतमस्ताय धीमहि तन्नो नारसिंहः प्रचोदयात् यदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् वैश्वानराय विद्महे नारीराय धीमहि तन्नो अग्नि प्रचोदयात् भास्कराय विद्महे महादेवराय धीमहि तन्नो आदित्य प्रचोदयात् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् पाञ्चजन्याय विद्महे पावमानाय धीमहि तन्नः शङ्कर प्रचोदयात् सरस्वत्यै च विद्महे विद्यारूपिण्यै च धीमहि तन्नो वाग्देवी प्रचोदयात् अन्नपूर्णाय विद्महे सर्वसञ्जीविन्यै
धीमहि तन्नः कामदकः प्रचोदयात् आत्यागनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गीः प्रचोदयात् भुजङ्गेशाय विद्महे सर्पराजा धीमहि सुब्रह्मण्यस्वामी प्रचोदयात् भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नो शास्तार प्रचोदयात् हरिहरपुत्राय विद्महे शबरिमले वासाय धीमहि तन्नो अय्यप्पस्वामीः प्रचोदयात् राजाधिराजाय प्रत्येकसागिनेः नमो वयं वैश्रवणाय कुर्महे समे कामान् कामकामाय वक्यं कामेश्वरो वैश्रवणो ददातुः कुबेराय वैश्रवणाय महाराजाय नमः वेदां ब्रह्मणो वेदामृतेन मृतां पुरितस्मै ब्रह्म च ब्रह्मा च आजुष्कीर्तिं प्रजानदुः प्रातःकालसन्ध्यापूजानकर्षिण हरिहरपुत्रय्यप्पस्वादिवताभिर्वः स्वस्तिः वेदोक्तसारः मन्त्रपुष्पं समर्पयामि वीरं महापूज्यं सर्वरक्षाकरं विभुं भारतीहृदयानन्दं शास्तारं प्रणमाम्यहं स्वामिये शरणमय्यप्पा विश्ववन्द्यं विष्णुशम्भो प्रियं सुतं चित्रप्रसादरतं शास्तारं प्रणमाम्यहं स्वामिये शरणमय्यप्पा कारुण्यामृतसागरं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहं स्वामिये शरणमय्यप्पा शत्रुविनाशनम् अस्मदिष्टप्रदातारं शास्तारं प्रणमाम्यहं स्वामिये शरणमय्यप्पा त्र्यम्बकपुरारीशं गणाधिपसमन्वितं गजारूढमहं वन्दे शास्तारं प्रणमाम्यहं स्वामिये शरणमय्यप्पा भूतं श्रीनिवासतनुद्भवं शिखिवाहनं वन्दे शास्तारं प्रणमाम्यहं स्वामिये शरणमय्यप्पा देवो महेश्वरः त्वं शास्तारम् अहं वन्दे महावैद्यदयानिधे स्वामिये शरणमय्यप्पा आनन्दा सर्वभूतः दयावरः रक्ष रक्ष महाबाहो शास्तारं तुभ्यं नमो नमः स्वामिये शरणमय्यप्पा विशालकं विचित्रवयोवसनवरुणोद्भवतामहस्तं मुत्तुङ्गरत्नमुकुटं कुटिलाग्रकेशं शास्तारं विष्णुवरदं शरणं प्रपद्ये स्वामिये शरणमय्यप्पा देवं मास्यतारिविनाशनं भक्ताभीष्टप्रदातारं शास्तारं प्रणमाम्यहं स्वामिये शरणमय्यप्पा तिलकं केरळे विग्रहं मास्तत्राणपरं देवं शास्तारं प्रणमाम्यहं स्वामिये शरणमय्यप्पा भक्तं नित्यशुद्धः पठेन्नरः तस्य प्रसन्नो भगवान् शास्तारं वसति मानसे स्वामिये शरणमय्यप्पा शरणमय्यप्पा ओम श्री हरिहरसानंद स्वामिये शरणमय्यप्पा